सहस्रदलपद्मस्य कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दुप्रभाजुष्टकरां वरां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभां शोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां रम्यां सुस्थिरयौवनां सर्वसम्पत्प्रधात्रीं च महालक्ष्मीं भजे शुभां। ध्यानेनानेन तं ध्यात्वा चोपचारैः सुसंयुतः। श्री आदिलक्ष्मीः द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीम् अहं भजे।